धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे ब्रह्मार्पणं ब्रह्महवि ब्रह्मार्पणो ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना पुरुषः सत्परः पार्थ भक्त्या लभ्यस्वानन्यया यस्यान्तः स्थानि भूतानि येन सर्वमिदं ततं पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहृतम् अस्नामि प्रयतात्मनः. Thank you for watching. Please subscribe.